तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजे क्षणा अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां दधुः कृष्णा त्वत्पुरोगताः तदनु काचना कृष्णा त्वत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्तुषीचिरं तव विभो परा कृष्णा कोमलं भुजं निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा ऊगचर्वितं प्रतिगृह्य तद् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामतां विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलैः कृष्णा वल्लवीजनैः सममुपागतो कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने घुसृणभासुरे कृष्णा पर्यशोपथाः कतिविधा कृपा कृष्णा केऽपि सर्वतो धृतदयोदयाः कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्णा मादृशेष्वपि इत्यभिहितो भवान् कृष्णा वल्लवीजनैः अयि कुमारिका राधे नैव शङ्क्यतां कठिनता मयि राधे प्रेमकातरे मयि तु चेतसो राधे वोऽनुवृत्तये कृतमिदं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यतां राधे रम्ययामिनी श्वनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्णा मोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुको कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात्। जय श्री कृष्ण।